नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलाञ्जनसमाभासं रविपुत्रं नियमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।